जब जुड़े लोग से लोग, वोट से वोट बने, तब लोकतंत्र का सिस्टम, मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन, नमस्काराः मित्राणि, स्वागतमस्ति भवतां मतदात्री समवाये कार्यक्रमे। अद्य वयं भवतां समक्षम् एकम् अतीव महत्वपूर्णं विषयमादाय प्रस्तुताः स्मः। अद्य वार्ता भविष्यति मतदातृकेन्द्रे मतदातॄणां कृते दीयमानानाम् आधारभूतसौविध्यानां विषये। सहैव दिव्याङ्गमित्रेभ्यः, वयोवृद्धेभ्यः, एकाकिनिवसद्भ्यः मतदातृभ्यः दीयमानस्य विशेषसौविध्यानां, येन ते सरलतया स्वमतदानं कर्तुं शक्नुयुः। न चलिष्यति कोऽपि व्याजः, मतदानं कर्तुम् अवश्यं यात। मित्राणि, अयं युवमण्डली देशस्य नागरिकेभ्यः दीयमानानां सौविध्यानां विषये बोधनाय निर्गतः वर्तते। भवतु, अनेन सहैव चलामः। कार्येण समयं निष्कासयत स्वसारं मातुलं पितृव्यं सर्वान् यावत् एतं सन्देशं प्रसारयत, मतदानाय अवश्यं यात। न चलिष्यति कोऽपि व्याजः, मतदानं कर्तुम् अवश्यं यात। मम सख्यः भ्राता पद्भ्यां दिव्याङ्गः अस्ति। तस्य चक्रासन्धिकासोपानम् आरुढुं न शक्यति। अनावश्यकं समस्या आयास्यति। अस्य निदानं ज्ञाप्ये। अनया लघुवार्तया किमर्थं त्रासः? प्रत्येकं मतदानकेन्द्रे समतलसोपानं स्वयंसेवकाः च भविष्यन्ति। सहैव बधिरमतदातृभ्यः आङ्गिकभाषायाः ज्ञानिनः अधिकारिणः, ये भवतां सहायतायै सर्वदा सज्जाः भवन्ति। दृष्टिबाधितमतदातृभ्यः ब्रेललिपेः EVM यन्त्रे अस्ति सुविधा। सहायकः भविष्यति। नास्ति चिन्तायाः विषयः। केवलं मतदानं मा त्यजतु। स्वस्य कामपि समस्यां सक्षमः इति अनुप्रयोगे पृच्छतु। सर्वविधं च निदानं प्राप्नोतु, तर्हि इदानीमेव सक्षमः इति अनुप्रयोगस्य अवाहरणं करोतु च। अन्यत् सर्वं पश्चात् बोधयतु। पूर्वं सूचयतु यत् किं सत्यमेव सर्वं महिलया प्रबन्धितं मतदानकेन्द्रं भवति। सत्यं ज्ञातवती महोदया। सर्वं महिलाप्रबन्धितं मतदानकेन्द्रं भवति, यस्य महिलाः एव सञ्चालनं कुर्वन्ति। तस्मिन् मतदानकेन्द्रे सर्वे पञ्जीकृताः मतदातारः, किं वा ते पुरुषाः, महिलाः, अन्ये सर्वेपि मतं दातुं शक्नुवन्ति। अनेन तस्मिन् मतदानकेन्द्रे सर्वे कर्मचारिणः महिलाः एव भवन्ति। अपि किं बालानां निरीक्षकस्य अपि सुविधा भवति तत्र? आम्, अवश्यं भवति। प्रत्येकं मतदानकेन्द्रे भवति। समीचीनं। राज, एतदपि विज्ञापयतु मतदानकेन्द्रेषु मतदातॄणां पङ्क्तेः कृते कथं प्रबन्धः भवति? श्रूयतां मीरे। प्रत्येकं मतदानकेन्द्रे 3 पङ्क्तयः भवन्ति। एका पङ्क्तिः पुरुषाणां कृते, एका महिलानां कृते, एका पङ्क्तिः वयोवृद्धानां च कृते, अथ च दिव्याङ्गमतदातॄणां कृते। अरे, मीरायाः विश्वासः एव न जायते। परन्तु मध्यप्रदेशस्य अस्माकं भगिनीं मीनूं शृणोतु। हमारा नाम मीनू है। हम रायपुरा के हैं, जिला पन्ना में है जो मध्य प्रदेश में। हम तो हमेशा ही वोट देवे जाते। ई बार वोट देवे गए थे तो हमने तो देखो होते महिलाओं का तो खूब सुविधा रही। और तो और बच्चों का, छोटे छोटे बच्चों का संभालने की बहुत अच्छी व्यवस्था रही। पानी पीवे की और बाथरूम की भी। अथ मीरे शृणोतु तर्हि जनपदनिर्वाचन अधिकारी जालोरस्य राजस्थानस्य निशान्तजैनः मतदानकेन्द्रेषु दीयमानानां सौविध्यानां विषये किं ज्ञापयति? मेरा नाम है निशांत जैन। मैं जिला निर्वाचन अधिकारी जालोर, राजस्थान। हाल ही में हमारे यहाँ विधानसभा चुनाव संपन्न हुए हैं और इस बार पूरी तरह सुनिश्चित किया गया है कि हर बूथ पर एश्योर्ड मिनिमम फैसिलिटीज, जो भी दिव्यांग मतदाता है उनके लिए व्हील चेयर, उनकी सहायता के लिए स्काउट गाइड, NSS के स्वयंसेवक, यहाँ तक कि महिलाओं के लिए फीमेल एम्प्लॉइज को भी हमने तैनात किया था। और इसके साथ स्पेशल बूथ भी थे। पूरे जिले में लगभग 40 महिलाओं द्वारा प्रबंधित बूथ थे, 40 युवाओं द्वारा थे और 5 बूथ, प्रत्येक विधानसभा क्षेत्र में एक एक बूथ
दिव्यांग कार्मिकों द्वारा प्रबंधित था, उन पर भी बहुत सुंदर व्यवस्थाएं की गई। और मैं आप सबसे अपील करना चाहता हूँ, जल्दी से देश का फॉर्म भरिए। देश का फॉर्म जो VHA ऐप पे उपलब्ध है, वहाँ पे जाके खुद को एनरोल कराइए। तर्हि किं ज्ञातवती मीरे, अर्थात न चलिष्यति कोऽपि व्याजः मतदानं कर्तुम् अवश्यं यातः। ओम, मम पितृव्यां यदि विश्वस्तः करिष्यति तर्हि अहं जानामि सा अधुना मतदानाय सज्जा एव न भवति, यत् कथं गच्छामि अस्मिन् वयसि। तर्हि मित्राणि, मीरा तु सहमता वर्तते मतदानाय, अथ इदानीं स्वपितृव्यामपि विश्वस्तां कर्तुम् इच्छति। किं सा विश्वस्ता भविष्यति? शृणुमः तावत्। नमस्ते पितृव्य। नमस्ते पितृव्य, नमस्ते। नमस्ते नमस्ते। पितृव्य, ज्ञापितवती आसं यत् वयं मतस्य मतदानस्य च विषये देशस्य नागरिकेषु जागरूकतायाः प्रयासं कुर्वन्तः स्मः, येन सर्वे जनाः मतदानस्य विषये जागरूकाः भवेयुः। किमपि त्वं कुरु मीरे, परं मां बोधनस्य प्रयासं मा कुरु। यदा समर्था आसं तदा सर्वदा मतं दत्तवती न वा? इदानीं शक्तिः एव न भवति। गृहात् गमनस्य अपि वृद्धानां कियती समस्या भवति। त्वं किं जानीहि? कदाचित् शौचालये गन्तव्यमस्ति, कदाचित् पिपासा बाधते, कदाचित् रक्तचापस्य समस्या, कदाचित् च मधुमेहस्य। कः प्रतीक्षां करिष्यति बहुकालं यावत् पङ्क्तौ? अथ महती व्यथा यत् कथं गच्छामि मतदानकेन्द्रं यावत्। अये पितृव्ये, प्रत्येकं मतदानकेन्द्रे शौचालयस्य व्यवस्था भवति। स एव आवश्यकवस्तूना चिकित्सायाः उपकरणस्य प्राथमिकोपचारस्य च औषधम् अपि भवति। अथ एकः स्वास्थ्यकार्यकर्ता अपि भवति। अतः परं चिकित्सासम्बन्धिना सौविध्याय सचलसहायकदलं भवति, यत् प्रत्येकं होरायां मतदानकेन्द्रस्य भ्रमणं करोति। वयोवृद्धानां दिव्याङ्गजनानां च पङ्क्तिः भिन्ना भवति। अथ तान् मतदानकेन्द्रं यावत् गमनाय यातायातस्य सुविधा व्यवस्था भवति। अरे समीचीनं, सत्यं सर्वविधा व्यवस्था कृता वर्तते। अहं तु न जातवती आसम्। एतानि मित्राणि तु मीरायाः पितृव्यां सहमतिमादाने परं गताः। अरे, एतानि किमर्थं किञ्चित् अप्रसन्नाः दृश्यन्ते? चलामः, शृणुमः तावत्। मीरे, पितृव्या तु बहु कृपणा वर्तते, चायमपि न अपाययत्। चलन्तु, अहमेव पायामि। अरे अरे ओ भ्रातः, चायत्रयं किञ्चित् पक्वटिकः च ददातु। निर्वाचने महिलानां संख्या निरन्तरम् अग्रे वर्धमाना वर्तते। अहं तु इच्छामि यत् कोऽपि त्यक्ता न भवेत् मतदानात्। अद्य तु मीरा सर्वं प्रयासं कृत्वा एव निश्चिन्ता भविष्यति। अरे वाह, का वार्ता अस्ति मीरे? अरे टोपो, भवान् अत्र किं करोति? अरे टोपो, कथमस्ति भवान्? भवन्तः तु अद्भुतं कार्यं कुर्वन्ति। एतावत् भ्रमित्वा मतदानाय सर्वान् जागृतं कुर्वन्ति। अहमपि चिन्तयन् आसम् यत् अहं जनान् ज्ञापयामि यत् दिव्याङ्गाः अपि अनाश्रमेण सरलतया च निश्चिन्तं मतदानं कर्तुं शक्नुवन्ति। अहं बोधयामि सर्वान् यत् अहं दिव्याङ्गजनः चक्रासन्दिकाम् आरुह्य अनायासम् आगन्तुं शक्नोमि। मम इयं चक्रासन्दिका समतलसोपाने अनायासम् आरूढा भवति। न चलिष्यति कोऽपि व्याजः मतदानं कर्तुम् अवश्यं यात। वा टोपो, समीचीनं। तर्हि सहैव एतदपि विज्ञापयतु यत् यदि कमपि कष्टम् आपतेत् तर्हि 1950 सङ्ख्यायाः दूरवाणीं कुर्यात्। नो चेत् सक्षमा वा PWD इति वा अनुप्रयोगस्य अवरोहणं कुर्यात्। आम् आम् जानामि, दिव्याङ्गजनानाम् अनुप्रयोगं यत् इदानीं सक्षमः इति अनुप्रयोगस्य नाम अस्ति। तर्हि वयोवृद्धजनाः अपि अस्य उपयोगं कर्तुं शक्नुवन्ति। अहं तु सर्वान् एतदेव कथयामि यत् मिलित्वा वदतु, स्वकर्तव्यं पालयिष्यामः, मतं दातुं यास्यामः। स्वकर्तव्यं पालयिष्यामः, मतं दातुं यास्यामः।
तर्हि मित्राणि, भवद्भिः श्रुतं टोपू भ्रातायाः दिव्यांगेभ्यः उपलब्धसुविधायाः विषये जागरूकः वर्तते। मित्राणि, इदानीम् एतावत्यः सुविधाः वर्तन्ते मतदानकेन्द्रे, यत् प्रत्येकं सौविध्यस्य सम्बन्धे यत् कुत्र किं कथं वर्तते तस्य सङ्केतकचित्राणि योजितानि वर्तन्ते, येन भवन्तः दिशायाः निर्देशः प्राप्नुवन्ति। तदपि न उबुध्यति चेत् भवान् स्वयं सेवकैः प्रष्टुं शक्नुवन्ति। तर्हि यामः अस्माकम् एकेन दिव्यांगमित्रेण सह मिलामः। मेरा नाम कृपा शंकर है और बुराड़ी क्षेत्र में यहाँ दिल्ली में हूँ। किसी अटेंडेंट को साथ में ले जा करके या तो फिर आप ब्रेल लिपि में पढ़ करके इंस्ट्रक्शंस को, और बटन आजकल जैसे मशीन के थ्रू जो हो रहा है उसमें मतदान करना होता है, तो उसके द्वारा हमें आसानी तो हुई है, क्योंकि अटेंडेंट के बिना भी हम ब्रेल में पढ़ करके उस चीज़ को कर पा रहे हैं। ये हमारे लिए एक अच्छी पहल है। अवधातव्यं यत् स्वमतदातृ पंजीकरण समये स्वस्याः दिव्यांगतायाः पूर्णम् अभिज्ञानं दातव्यम्। तर्हि भवतां कृते उचिता सहायता व्यवस्था क्रियते। यदि भवता स्वस्याः दिव्यांगतायाः अभिज्ञानं न दत्तं तर्हि स्वीयेन केन्द्रस्तरेण अधिकारिणा सम्पर्कं करोतु, स्वीयं पूर्णम् अभिज्ञानं ददातु, येन भवन्तः मतदानकेन्द्रे सर्वाणि सौविध्यानि प्राप्स्यन्ति, यस्य भवान् अधिकारी अपि अस्ति। हमारा नाम रमेश है जी। हाँ जी, हमने दे दिया जी अपनी दिव्यांगता के बारे में पूरा विवरण। हमने सक्षम ऐप पर वो रजिस्ट्रेशन करवा दिया है और अपना फ़ोन नंबर और ईमेल भी दे रखा है हमने। अब ज़रूरी जानकारी हमें पूरी आसानी से निर्वाचन आयोग से मिलती रहेगी। मित्राणि, इदानीं समयः अस्ति अद्यतनीयं प्रश्नं प्रष्टुं। वयम् आशास्महे यत् भवता कार्यक्रमः अवधानेन श्रुतः। तेन इदानीं श्रूयताम् अद्यतनीयः प्रश्नः। इदानीम् अद्यतनीयः प्रश्नः अस्ति, दृष्टिबाधित मतदातॄणां कृते मतदानस्य सौविध्याय EVM इति यन्त्रे का लिपिः प्रयुज्यते? अथ पूर्वतनाङ्के पृष्टस्य प्रश्नस्य उत्तरमस्ति सक्षमः इति अनुप्रयोगः। विजेतुः नाम अस्ति वारिश अली खानः, संजय नगरम्, ऐशबागः, लक्ष्मणपुरम्, उत्तर प्रदेशः। बहवः शुभाशयाः। इदानीं समयः वर्तते रुचिकरस्य तथ्यस्य। सर्वं महिलाभिः प्रबन्धितं मतदानकेन्द्रं जानन्ति भवन्तः। अस्य आरम्भः एकेन प्रयोगत्वेन पश्चिमे बङ्गे 14-2000 वर्षे लोकसभायाः निर्वाचने कृतः आसीत्। अस्य साफल्येन उत्साहितः भूत्वा 15-2000 वर्षे बिहारस्य विधानसभायाः निर्वाचने गया जनपदे अस्य पुनरावृत्तिः कृता आसीत्। अस्मिन् चक्रेपि मतदानकेन्द्रे प्रतिनियुक्ताः अधिकारिण्यः अपि महिलाः एव आसन्। अस्ति वा न रोचकः? मैं के मोहम्मद, आर्कियोलॉजिस्ट एंड पद्मश्री अवार्डी। वोट करना मैं अपना अधिकार समझता हूँ, इसलिए मैं हमेशा वोट करते आया। मैं अंकुर धामा, अर्जुन अवार्डी, एशियन पैरा गेम्स गोल्ड मेडलिस्ट। मैं अपना वोट हर बार देने जाता हूँ। EVM पे ब्रेल का ऑप्शन होना मेरे बहुत काम का है। प्रिय मित्राणि, आशासे यत् मतदान केन्द्रे उपलभ्यमानानां सौविध्यानां विषये यावन्तः प्रश्नाः भवतां मनस्सु आसन्, तेषाम् उत्तराणि भवद्भिः अद्य मतदातृस्थानककार्यक्रमे अवश्यं प्राप्तानि स्युः। मतदान केन्द्रे न भविष्यति किमपि असौविध्यम्। पानीयं जलस्य, स्वच्छ शौचालयस्य, स्वयंसेवकस्य, समतलसोपानस्य च मिलिष्यति सौविध्यम्। प्रियमित्राणि, अस्माकम् एतावदेव कथनमस्ति यत् भवन्तः मतं मतदानं च प्रति जागरूकाः भवन्तु। अग्रिमे सप्ताहे एतस्मिन्नेव दिने पुनर्मिलामः। भवन्तः स्वस्थाः प्रसन्नाः स्युः। नमस्कारः। मतदाता जंक्शन मतदाता जंक्शन मतदाता जंक्शन मतदाता जंक्शन।